शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। आपतापमहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। मनोज्जपं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकम् अक्षरं पुंसां महापात्र। अथ सप्तषष्टितमः सर्गः। एवमुक्तस्तु हनुमान् राघवेण महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। इदमुक्तवती देवी जानकी पुरुषर्षभ पूर्ववृत्तमभिज्ञानं चित्रकूटे यथा तथं सुखसुप्तात्तया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोत्पत्य विददारस्तनान्तरे पर्यायेण च सुप्तस्त्वं देव्यङ्के भरताग्रज पुनश्च किल पक्षी स देव्या जनयति व्यथाम् पुनः पुनरुपागम्य विददारभृशं किल ततस्त्वं बोधितस्तस्याः शोणितेन समुक्षितः वायसेन च तेनैव सततं बाध्यमानय बोधितः किल देव्या त्वं सुखसुप्तः परं तप तां तु दृष्ट्वा महाबाहो दारिताञ्च स्तनान्तरे आसीविषैव क्रुद्धो निःश्वसन्नभ्यभाषथाः नखाग्रैः केन ते भीरुदारितं तु स्तनान्तरं कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना निरीक्षमाणः सहसा वायसं समवैक्षथाः नखैः सरुधिरैस्तीक्ष्णैस्तामेवाभिमुखं स्थितम् सुतः किल सशक्रस्य वायसः पतताम्बरः धरान्तरचरः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहो कोपसंवर्तिते क्षणः वायसे त्वं क्रुधाः क्रूरां मतिं मतिमताम्बर सदर्भं संस्तराद्गृह्य ब्रह्मास्त्रेण ह्ययोजयः सदीप्तैव कालाग्निर्जज्वालाभिमुखः खगम् क्षिप्तवांस्त्वं प्रदीप्तं हि दर्भं तं वायसं प्रति ततस्तु वायसं दीप्तः सदर्भोऽनुजगामः स पित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य त्रातारं नाधिगच्छति पुनरेवागतस्त्रस्तः त्वत्सकाशमरिन्दम सतं निपतितं भूमौ शरण्यः शरणागतं वधार्हमपि काकुत्स्थकृपया पर्यपालयः मोघमस्त्रं न शक्यं तु कर्तुमित्येव राघव भवांस्तस्याक्षिका कस्य हिनस्ति स्म सदक्षिणम् रामत्वां स नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तु तदा काकः प्रतिपेदे स्वमालयम् एवमस्त्रविदां श्रेष्ठः सत्त्ववान् शीलवानपि किमर्थमस्त्रं रक्षस्सु न योजयति राघवः न नागा नापि गन्धर्वा नासुरा न मरुद्गणाः न च सर्वे रणे शक्ता रामं प्रतिसमासितुम् तस्य वीर्यवतः कश्चिद्यद्यस्ति मयि सम्भ्रमः क्षिप्रं सुनिशितैर्बाणैर्हन्यतां युधि रावणः भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्थं नरवरो न मां रक्षति राघवः शक्तौ तौ पुरुषौ व्याघ्रौ वायुवग्निसमतेजसौ
सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन्मादस्ति न संशयः समर्थौ सहितौ यन्मां नावेक्षेते परं तपौ वैदेह्या वचनं श्रुत्वा करुणं साश्रुभाषितं पुनरप्यहमार्यां तामिदं वचनमब्रुवम् त्वच्छोकविमुखो रामो देवि सत्येन ते शपे रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते कथञ्चिद्भवती दृष्टा न कालः परिशोचितुम् अस्मिन् मुहूर्ते दुःखानामन्तं द्रक्ष्यसि भामिनी तावुभौ नरशार्दूलौ राजपुत्रावनिन्दितौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बान्धवं राघवस्त्वां वरारोहे स्वां पुरीं नयते ध्रुवम् यत्तु रामो विजानीयादभिज्ञानमनिन्दिते प्रीतिसञ्जननं तस्य प्रदातुं त्वमिहार्हसि साभिवीक्ष्य दिशः सर्वा वेण्युद्ग्रथितमुत्तमं मुक्त्वा वस्त्राद्ददौ मह्यं मणिमेतं महाबल प्रतिगृह्य मणिं दिव्यं तव हेतो रघूद्वः शिरसा तां प्रणम्यार्यामहमागमने त्वरे गमने च कृतोत्साहमवेक्ष्य वरवर्णिनी विवर्धमानं च हिमामुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पसन्दिग्धभाषिणी ममोत्पतनसम्भ्रान्ता शोकवेगसमाहता हनुमन् सिंहसङ्काशा उभौ तौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम् यथा स च महाबाहुर्मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च तेध्वास्तु हरिप्रवीर एतत्तवार्या नृपराजसिंह सीतावचः प्राह विषादपूर्वम् एतच्च बुद्ध्वा गरितं मया त्वं श्रद्धत्स्व सीतां कुशलां समग्राम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 67तमः सर्गः। अथ 68तमः सर्गः। अथाहमुत्तरं देव्या पुनरुक्तः स सम्भ्रमः तव स्नेहान्नरव्याघ्रसौहार्दादनुमान्य वै एवं बहुविधं वाच्यो रामो दाशरथिस्त्वया यथा मामाप्नुयात् शीघ्रं हत्वा रावणमाहवे यदि वा मन्यसे वीरवसैकाहमरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चाप्यल्पभाग्यायाः सान्निध्यात्तव वीर्यवन् अस्य शोकविपाकस्य मुहूर्तं स्याद्विमोक्षणम् गते हि त्वयि विक्रान्ते पुनरागमनाय वै प्राणानामपि सन्देहो मम स्यान्नात्र संशयः तवादर्शनजः शोको भूयो मां परितापयेत् दुःखात् दुःखपराभूतां दुर्गतां दुःखभागिनीम् अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहांस्त्वत्सहायेषु हर्यवृक्षेषु हरीश्वर कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्यवृक्षसैन्यानि तव्वा नरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्ति स्याद्वैनतेयस्य तव वा मारुतस्य वा तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं ब्रूहि कार्यविदाम्बर काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्नयशस्यस्ते बलोदयः
बलैः समग्रैर्यदि मां हत्वा रावणमाहवे विजयी स्वां पुरीं रामो नयेत् तत्स्याद्यशस्करम् यथाहं तस्य वीरस्य वनादुपधिना हृता रक्षसा तद्भयादेव तथा नार्हति राघवः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थस्तत्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तमनुरूपं महात्मनः भवत्याहवशूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्याहं ततस्येषं वाक्यमुत्तरमब्रुवम् देवि हर्युरुक्षसैन्यानामीश्वरः प्लवताम्बरः सुग्रीवः सत्त्वसम्पन्नस्तवार्थे कृतनिश्चयः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनः सङ्कल्पसम्पाता निदेशे हरयः स्थिताः येषां नोपरिनाधस्तान्न तिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजसः असकृत्तैर्महाभागैर्वानरैर्बलदर्पितैः प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हि इतरे जनाः तदलं परितापेन देवि मन्युर्व्यपयितु ते एकोत्पातेन वै लङ्काम् एष्यन्ति हर्यूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विवोदितौ त्वत्सकाशं महाभागे नृसिंहावागमिष्यतः अरिघ्नं सिंहसङ्काशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितम् नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शीलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुक्षानामचिरात् श्रोष्यसि स्वनम् निवृत्तवनवासं च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् ततो मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता जगाम शान्तिं मम मैथिलात्मजा तवापि शोकेन तदाभिपीडिता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 68तमः सर्गः श्रीमत्सुन्दरकाण्डः समाप्तः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् परिपालयन्तां न्यायेन मार्गेण महिंसा गोभ्राह्मणेभ्यो शुभमत्यन्तं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्यन्ति पृथ्वी सत्यशालिनी तेषोऽयं शोभरहितो ब्राह्मणाः सन्तु निर्भयाः लाभस्तेषां जपस्तेषां पुलस्तेषां पराजयः येषां दिवरश्यामो हृदयस्थो जनार्दनः रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः मंगलम कौसलेन्द्राय महनीय गुणाब्जये चक्रवर्ती तनुजाय सर्वभौमाय मंगलम कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा अनुष्कृते स्वभावात् करोमि यत् सकलं परस्मै नारायणाय इति समर्पयामि।